संस्कृतभाषायाः अन्यादृशम् अस्ति महत्त्वं यत् अन्यस्याः कस्याः भाषायाः नास्ति। तादृशं महत्त्वं आवहन्ति इयं संस्कृतभाषा अस्माभिः अवश्यम् अभ्यसनीया इत्यत्र नास्ति संशयस्य लेशोऽपि। परन्तु संस्कृतविद्वेषिणां दुष्प्रचारैः अस्मदीयेषु लोकेषु नाम जनेषु संस्कृतविषये श्रद्धा नितरां न्यूना भवति। कारणमभूत्। अतः तस्य कारणस्य परिहारे कृते सति संस्कृते श्रद्धा स्वयमेव उत्पद्यते इति। अतः संस्कृतविषयकः अपोहः अस्माभिः दूरीकरणीयः। तत् अपोहः कथं वर्तते? इयं भाषा नितरां क्लिष्टा। कुतः परिश्रमः कर्तव्यः? अन्यः अपोहः इयं कस्याः मातृभाषा नास्ति। अतः किमर्थम् अस्माभिः अत्र श्रमः आचरणीयः? एते भ्रमाः अस्माभिः सर्वथैव दूरीकरणीयाः। तत्र आदिमः भ्रमः इयं भाषा क्लिष्टा। तत्र इदं विचारणीयम्। किं नाम क्लिष्टत्वं? भाषा अतिशयत्वं वा अथवा व्याकरणनियमबाहुल्यं वा? तदुभयमपि क्लिष्टत्वे प्रयोजनं न भवितुमर्हति। यतः कस्याः भाषायाः व्याकरणं नास्ति। कुत्र वा व्याकरणनियमाः न सन्ति? किं कर्णाटकभाषायाः व्याकरणं नास्ति वा? आन्ध्रभाषायाः नास्ति वा? तमिळभाषायाः नास्ति वा? अनन्ततो आङ्ग्लभाषायाः नास्ति वा व्याकरणं? तत्रापि व्याकरणमस्ति। तत्रापि सन्ति केचन नियमाः। ते नियमाः अनुसन्धनीया एव। तान् नियमान् अनुसृत्यैव सा भाषा अस्माभिः भाषणीया भवति। तेषां नियमानाम् उल्लङ्घने तत्रापि प्रसिद्धयत्वमागच्छन्ति। तादृशनियमान् उल्लङ्घ्य यो भाषते तं वयं कथयामः अयं सिद्धं भाषते। एवञ्च सर्वासु भाषासु व्याकरणनियमेषु किमर्थम् एवमेव भाषा परिस्यते? अत्र व्याकरणनियमाः भवन्ति। ते नियमाः अस्माभिः ज्ञातुं न शक्यन्ते। अतः सिद्धं भाष्यं वयं न शक्नुमः इति अस्या एव भाषायाः कृते उच्यते। अतः इयं भाषा क्लिष्टा इति विद्यते तन्मुखा इयं भाषा न क्लिष्टा। अभ्यासे कृते का भाषा क्लिष्टा न भवति। अनभ्यासेन सर्वापि भाषा क्लिष्टैव भवति। अतः इयं भाषा क्लिष्टा अभ्यसितुमनलः व्याकरणनियमभूयिष्ठा। अतः अत्र अस्माभिः परिश्रमो न कर्तव्यः इति उच्यते। तदत्यन्तं मिथ्या। अयं भाषा अभ्यासे कृते नितरां सरला भवति। अत्यन्तं मनोहारिणी इयं भाषा। प्राचीनानां कवीनां नाटकेषु काव्येषु गद्यप्रबन्धेषु च परिदृश्यमानेषु अवलोक्यमानेषु पठ्यमानेषु कियानन्दः अस्माभिः अनुभूयते। सः आनन्दः स्वयमेव अनुभूतव्यः।
न तु सः वर्णयितुं शक्यते। भगवता आदिकविना वाल्मीकिना विरचितं श्रीमद्रामायणं वचनं कीदृशं वा आनन्दम् अनुभवति सः पठिता। सः आनन्दः अनुवादग्रन्थानाम् अवलोकनेन नायते। आनन्दः अनुवादग्रन्थानाम् अवलोकनेन नायते कृत्वा मूलग्रन्थे एव पठति। कालिदासस्य रघुवंशकाव्ये पठ्यमाने कीदृशः हर्षातिरेको जायते, शाकुन्तलनाटके दृश्यमाने कीदृशः मोदातिशयः जायते। अन्यच्च अस्मिन् भारते यावन्तः दार्शनिकाः आसन् ते सर्वेपि अनैव भाषया स्वीयं दर्शनं प्राचारयन्। न्याये वा भवतु, व्याकरणे भवतु, वेदान्ते वा, मीमांसे वा, योगे वा, साङ्ख्ये वा, नास्तिकदार्शनिकाः अपि इमामेव भाषां स्वीकृतवन्तः स्वीयदर्शनस्य प्रचारार्थं। जैनदर्शने, बौद्धदर्शने च कियन्तो ग्रन्थाः संस्कृते सन्ति। ते सर्वे किमर्थम् इमां भाषाम् आश्रित्य स्वीयं दर्शनं प्राचार्यं। यदि इयं भाषा अस्माभिः आश्रीयते तदा बहुप्रसारो भवितुमर्हति इति धिया। यदि संस्कृतं विहाय अन्यया भाषया ते स्वग्रन्थान् निर्मितवन्तः भविष्यन् तदा संस्कृतग्रन्थे यादृशः प्रचारो बभूव तादृशः प्रचारो भवितुमर्हति इति सम्यक् आचरितवन्तः। अतः यदि अस्मदीयः विचारः प्रचारपथम् आनेयः तदा अवश्यम् इयं संस्कृतभाषैव आश्रयणीया इति ते निरधारयन्। अत एव संस्कृते स्वीयान् ग्रन्थान् विलेखितुम्। एवं रीत्या नास्तिकाः ईश्वर अनभ्युपगत्तारो वेदब्राह्मण्यम् अनभ्युपगच्छन्तोऽपि संस्कृतभाषाविषये तादृशीं प्रीतिं यदा अवहन् तदा वयं सर्वे आस्तिकाः स्मः, वैदिकाः स्मः, वेदब्राह्मण्यम् अभ्युपगच्छन्तः संस्कृतविषये श्रद्धां न प्रदर्शयेम सः महान् अपराधः। तादृशः अपराधः अस्माभिः न कदापि करणीयः। संस्कृतविषये अस्माभिः अवश्यं श्रद्धा आकलनीया, सम्पादनीया। संस्कृतभाषायां भाषितुं प्रयत्नः अवश्यं कर्तव्यः। प्रयत्ने कृते सर्वं सिद्ध्यत्येव। प्रयत्ने एव न क्रियते न किञ्चित् सिद्ध्यति। अगच्छन् वैनतेयो पदमेकं न गच्छति, गच्छन् पिपीलिको याति भोजनानां शतानि। अतः अस्माभिः संस्कृताभ्यासे प्रयत्नः कर्तव्यः। कृते च प्रयत्ने अवश्यं वयं संस्कृतेन सम्भाषणं प्रभवामः। इदं मनसि कृत्य इयं संस्कृतभारती संस्कृतसम्भाषणशिबिराणि आयोजयति नितरां प्रमोदः। अत्र बहवः माणवकाः, बह्व्यः छात्राः सममिदं संस्कृतविषये महतीं श्रद्धां प्रादर्शयन् संस्कृते सम्भाषितुं प्रयत्नं विहितवन्तः। ईषदीषत् संस्कृते सम्भाषितुं शक्तिमपि प्राप्तवन्तः इति नितरां वदामि। अयं प्रयत्नः अग्रेपि अनुवर्तताम्। एतावता अयं प्रयत्नः न त्यक्तव्यः, इयं श्रद्धा न हातव्या। अग्रे अनयैव
श्रद्धया संस्कृतसम्भाषणार्थं प्रयत्नः विधीयताम्। संस्कृते अत्र उपस्थिताः सम्भाष्य अस्मान् इतोपि अधिकम् आनन्दयन्ति इति कथयामि। श्रीमान् महेशकाकर्करः महत्या श्रद्धया कार्यक्रमम् आयोजितवान्। अन्ये सर्वेपि तस्मै विशेषतः सहयोगं यथाशिशुः। अतः तान् सर्वानपि आशीर्भिः समभिवर्धयामि। भगवती शारदा परमेश्वरी सर्वेभ्योऽपि संस्कृतविषये विशिष्टां श्रद्धां वितीर्य सर्वानपि संस्कृतसम्भाषणनिपुणान् विदधातु इति पुनः भगवतीं शारदां सम्प्रार्थ्य भवद्भ्यः सर्वेभ्योऽपि भवतीभ्यः सर्वाभ्योऽपि आशिषः वितीर्य भाषणमत्र